माराध्यगौरीशम् देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनम् नाम्नाम् कवचं प्रजपे सदा सारात्सारतरम् पुण्यं गुह्याद्गुह्यतरं शुभम् महादेवस्य कवचम् मृतसञ्जीवनामकम् समाहितमनुभूत्वा शृणुष्व कवचम् शुभम् श्रुत्वे तदिव्यकवचम् रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिसेवितम् मृत्युञ्जये महादेवम् प्राच्याम् माम् पातु सर्वदा दधानं शक्तिमभयां त्रिमुकं षड्भुजं प्रभुम् सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा अष्टादशभुजोपेतो धण्डाभयकरो विभुम् यमरूपि महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो रक्षो रक्षोरूपि महेशो मां नैऋत्यां सर्वदावतु सर्व सर्वरत्नकरनिषेवितम् वरुणात्ममहादेवं पच्यमे मां सदावतु गदाभयकरं प्राणनायकं सर्वदा गतिं वायव्यां मारुतात्म शङ्करं पातु सर्वदा शङ्काभयकरोस्तु मां नायकं परमेश्वरम् सर्वात्मातरधिग्भागे पातु मां शङ्करं प्रभुं शूलाभयकरं सर्वविद्यानामधिनायकम् ईशानात्म तथैशान्यं पातु मां परमेश्वरम् ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधं सदावतु दावतु शिवो मे शङ्करं पातु ललाटं चन्द्रशेखरम् भ्रूमध्यां सर्वलोकेशसे त्रिनेत्रो लोचनेऽवतु भ्रूयुग्मां गिरिशं पातु कर्णौ पातु महेश्वरं नासिकां मे महादेव औष्टो पातु वृषध्वजम् जिह्वां मे दक्षिणामूर्ति वतु गिरिशोऽवतु जये मुखं पातु कण्ठं मे नागभूषणं पिनाकि मत्करौ पातु त्रिशूलिहृदयं मम पञ्चव्रक्तस्तनौ पातु उदरं जगदीश्वरं नाभिं पातु विरूपाक्षं पार्श्व मे पार्वतीपतिं कटिध्वयं गिरिशो मे पृष्टं मे प्रमदाधिपं गुह्यं महेश्वरं पातु ममेरु पातु भैरवम् जानुनी मे जगद्धर्ता जंगे मे जगदंबिका पादौ पाध मे पातु लोकवंद्य सदा शिव गिरीशं पातु मे भार्यव पा सुता मृत्युंजे मयुष्यम चित्तं मे गणनायकम् सर्वाङ्गं मे सदा पातु कालकालं सदाशिवम् एतैकवचं पुण्यं देवतानां च दुर्लभम् मृतसञ्जीवनं नाम्नाम् महादेवेन कीर्ततं सहस्रावर्तनं चास्य पुरच्चरणमिरितं यः पटे श्रावये श्रुसमाहितं सकालमृत्युं सधायुष्यं समश्नुते हसेन वायधा सृष्ट्वा मृतं सञ्जीवयस्यसौ अधयो व्यादयस्तस्य नाभवति कदाचन कालमृत्युमपि प्राप्तं मसौ जयति सर्वदा अनिमादिगुणैश्वर्यं लभते मानवोत्तमम् यथारम्भे पठि त्वेधम् अष्टाविंशतिवारकं युद्धमध्ये स्थितं शत्रुं सध्यां सर्वेन्न दृश्यते न ब्रह्मादीनि चास्राणि क्षयं कुर्वाति तस्य वै विजयम लबते देवा युद्ध मध्येपि सर्वदा प्रातुरद्धाय सततम् यः पठेत खवचम शुभम अक्षयम लबते सौख्यं इहलोक परत्र च सर्व व्याधि विनिर्मुक्तं अजरामरणो भूत्वा सदा षोडशवार्षिकं विचारित्या किलन् लोकान् प्राप्यभोगाञ्च दुर्लभम् तस्मादिदिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्नाम् देवतैरपि दुर्लभं मृतसञ्जीवनं नाम्नां देवतैरपि दुर्लभम् इति श्रीवसिष्ठमहामुनिविरचितं मृतसञ्जीवनकवचं सम्पूर्णम् ॐ नमः शिवाय